कृष्णपरब्रह्मणे नमः। अरुणाय नमः, अचलाय नमः, रमणाय नमः, रामकृष्णाय नमः, श्रीदत्तगुरुभ्यो नमः. ఇది నారాయణీయం 32వ దశకం మత్స్యావతారం. మొత్తం శ్లోకాలు చెప్పుకుందాం. పురాహయగ్రీవ మహాసురేణ షష్టాంతరాంతో జతకాండకల్పే నిద్రోన్ముఖ బ్రహ్మముఖాధృతేషు వేదేష్వధిసః కిల మత్స్యరూపం సత్యవ్రతస్య ద్రమిళాధిభర్తృ నదీజలే తర్పయతస్తదానీ कराञ्जलौ संजलिताकृतिस्त्वम् अदृश्यधां कश्चन बालमीनः क्लिप्तं जले त्वां चकितं विलोक्य निन्येम्बुपात्तेन मुनिस्वगेहम् स्वल्पैरहूभिः कलसीञ्च कूपम् वापीं सरश्चानसिषे विभो त्वं योगप्रभावात् भवदाज्ञयैव नीतस्ततस्त्वं मुनीनां पयोधिं पृष्टो मुना कल्पदिदृक्षुमेनं सप्ताहमास्येति वदन्नयासि प्राप्ते त्वदुक्ते हनिवारधारा परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सार्धमपारवारिण न्युद्घूर्णमानः शरणं ययौ त्वाम् धरां त्वदादेशकरीमवाप्तां नौरूपिणीमारुरुहुस्त्वदाते तत्कम्पकम्प्रेषु च तेषु भूय त्यमम्बुदेराविरभूर्महीयान् जुषाकृतिं योजनलक्ष्यदीर्घां ददानमुच्चैस्तरतेजसं त्वां निरीक्ष्य तृष्णामुनयः स्वदुक्त्वा त्वत्तुङ्गशृङ्गे धरणीं बबन्धुः आपृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् स्तम्तूयमानो नृवरेण तेन ज्ञानं परं चोपदिशन्नचारी कल्पावधौ सप्तमुनीन् पुरोवत् प्रस्थाप्य सत्यव्रतभूमिपं तं वैवस्वताख्यम् अनुमाददानः क्रोधाधयग्रीवमभिद्रुतोऽभूत् स्वतुङ्गशृङ्गक्षतवक्षसं तं निपात्य दैत्यं निगमान् गृहीत्वा विरिञ्चये प्रीतहृदे ददानः प्रभञ्जनागारपते प्रपाय. कृष्णार्पणम्.